अथ लक्ष्मी सूक्तं ऋग्वेद परिशिष्टस्थम्। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह स्वाहा। ओम ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं गामश्वं पुरुषानहम्। ओम अश्वपूर्णामृतमध्यां हस्तिनादप्रमोदिनीं श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषताम्। ओम कां स्वस्मितां हिरण्यप्राकारमार्धां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्मितां पद्मवर्णां तामिहोपह्वये श्रियम्। ओम चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मनेमिं शरणमहं प्रपद्ये अलक्ष्मीर्मे नश्यतां त्वां वृणोमि। ओम आदित्यवर्णे तपसो अधिजातो वनस्पतिस्तव वृक्षो अत बिल्वः तस्य फलानि तपसा नुदन्तु मायान्तरायाच्च बाह्या अलक्ष्मीः। ओम उवैतु मां देवसकः कीर्तिश्च मणिना सह प्रादुर्भूतो अस्मि रास्ते अस्मिन् कीर्तिं वृद्धिं ददातु मे। ओम क्षुत्पिपासामलां ज्येष्ठा अलक्ष्मीं नाशयाम्यहम् अभूतिमसमृद्धिं च सर्वां निर्नुद मे गृहात्। ओम गन्धद्वारं दुरादर्शां नित्यपुष्टां करीशिनीं ईश्वरीं सर्वभूतानां तामिहोपह्वये श्रियम्। ओम मनसः काममाकूतिं वाजः सत्यमसीमहि पशूनां रूपमन्नस्य मयि श्रेः श्रेयतां यशः। ओम कर्धमेन प्रजाभूता मयि सम्भव कर्धम श्रियं भासय मे कुले मातरं पद्ममालिनीम्। ओम आपः सृजन्तु सिग्धानि सिक्लीतवसमे गृहे निज देवीं मातरं श्रियं वासय मे कुले। ओम आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। ओम आर्द्रां यः करिणीं यष्टिं पिङ्गलां पद्ममालिनां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह। ओम ताम् आवह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरुषानहम्। ओम यः शुचिः प्रयतो भूत्वा जुहुयदाज्यमन्वहम् श्रियः पञ्चदशं च श्रीकामः सततं जपे।